ॐ स्थिराय नमः। ॐ स्थानवे नमः। ॐ प्रभवे नमः। ॐ भीमाय नमः। ॐ प्रभराय नमः। ॐ वरदाय नमः। ॐ वराय नमः। ॐ सर्वात्मने नमः। ॐ सर्वविख्याताय नमः। ॐ सर्वस्मै नमः। ॐ सर्वकराय नमः। ॐ भवाय नमः। ॐ जटिने नमः। ॐ चर्मिणे नमः। ॐ शिखण्डिने नमः। ॐ सर्वाङ्गाय नमः। ॐ सर्वभावनाय नमः। ॐ हराय नमः। ॐ हरिणाक्षाय नमः। ॐ सर्वभूतहराय नमः। ॐ प्रभवे नमः। ॐ प्रवृत्तये नमः। ॐ निवृत्तये नमः। ॐ नियताय नमः। ॐ शाश्वताय नमः। ॐ ध्रुवाय नमः। ॐ श्मशानवासिने नमः। ॐ भगवते नमः। ॐ खेचराय नमः। ॐ गोचराय नमः। ॐ मर्दनाय नमः। ॐ अभिवाद्याय नमः। ॐ महाकर्मणे नमः। ॐ तपस्विने नमः। ॐ भूतभावनाय नमः। ॐ उन्मत्तवेषप्रच्छन्नाय नमः। ॐ सर्वलोकप्रजापतये नमः। ॐ महारूपाय नमः। ॐ महाकायाय नमः। ॐ ऋषरूपाय नमः। ॐ महायशसे नमः। ॐ महात्मने नमः। ॐ सर्वभूतात्मने नमः। ॐ विश्वरूपाय नमः। ॐ महाहनवे नमः। ॐ लोकपालाय नमः। ॐ अन्तर्हितात्मने नमः। ॐ प्रसादाय नमः। ॐ हयगर्तभये नमः। ॐ पवित्राय नमः। ॐ महते नमः। ॐ नियमाय नमः। ॐ नियमाश्रिताय नमः। ॐ सर्वकर्मणे नमः। ॐ स्वयंभूताय नमः। ॐ आदये नमः। ॐ आदिकराय नमः। ॐ निधये नमः। ॐ सहस्राक्षाय नमः। ॐ विशालाक्षाय नमः। ॐ सोमाय नमः। ॐ नक्षत्रसाधकाय नमः। ॐ चन्द्राय नमः। ॐ सूर्याय नमः। ॐ शनये नमः। ॐ केतवे नमः। ॐ ग्रहाय नमः। ॐ गृहपतये नमः। ॐ वराय नमः। ॐ अत्रये नमः। ॐ अत्रया नमस्कर्त्रे नमः। ॐ मृगबाणार्पणाय नमः। ॐ अनगाय नमः। ॐ महातपसे नमः। ॐ घोरतपसे नमः। ॐ अधीनाय नमः। ॐ दीनसाधकाय नमः। ॐ संवत्सरकराय नमः। ॐ मन्त्राय नमः। ॐ प्रमाणाय नमः। ॐ परमाय तपसे नमः। ॐ योगिने नमः। ॐ योज्याय नमः। ॐ महाबीजाय नमः। ॐ महारेतसे नमः। ॐ महाबलाय नमः। ॐ सुवर्णरेतसे नमः। ॐ सर्वज्ञाय नमः। ॐ सुबीजाय नमः। ॐ बीजभागनाय नमः। ॐ दशबाहवे नमः। ॐ अनिमिषाय नमः। ॐ नीलकण्ठाय नमः। ॐ उमापतये नमः। ॐ विश्वरूपाय नमः। ॐ स्वयं श्रेष्ठाय नमः। ॐ बलवीराय नमः। ॐ अवलोकनाय नमः। ॐ गणकर्त्रे नमः। ॐ गणपतये नमः। ॐ दिग्वाससे नमः। ॐ कामाय नमः। ॐ मन्त्रविदे नमः। ॐ परमाय मन्त्राय नमः। ॐ सर्वभावकराय नमः। ॐ हराय नमः। ॐ कमण्डलुधराय नमः। ॐ दण्डिने नमः। ॐ बाणहस्ताय नमः। ॐ कपालपते नमः। ॐ असनये नमः। ॐ शतघ्निने नमः। ॐ खड्गिने नमः। ॐ पट्टिशिने नमः। ॐ आयुधिने नमः। ॐ महते नमः। ॐ शुभहस्ताय नमः। ॐ सुरूपाय नमः। ॐ तेजसे नमः। ॐ तेजस्करनिधये नमः। ॐ उष्णीषिणे नमः। ॐ सुवक्त्राय नमः। ॐ उदग्राय नमः। ॐ विनताय नमः। ॐ दीर्घाय नमः। ॐ हरिकेशाय नमः। ॐ सुतीर्थाय नमः। ॐ कृष्णाय नमः। ॐ शुकालरूपाय नमः। ॐ सिद्धार्थाय नमः। ॐ मुण्डाय नमः। ॐ सर्वशुभङ्कराय नमः। ॐ अजाय नमः। ॐ बाहुरूपाय नमः। ॐ गन्धधारिणे नमः। ॐ कपर्दिने नमः। ॐ ऊर्ध्वरेतसे नमः। ॐ ऊर्ध्वलिङ्गाय नमः। ॐ ऊर्ध्वशायिने नमः। ॐ नभस्थलाय नमः। ॐ त्रिजटिने नमः। ॐ क्षीरवाससे नमः। ॐ रुद्राय नमः। ॐ सेनापतये नमः। ॐ विभवे नमः। ॐ महच्चराय नमः। ॐ नक्तञ्चराय नमः। ॐ दिग्ममन्यवे नमः। ॐ सुवर्चसाय नमः। ॐ गजग्ने नमः। ॐ दैत्यग्ने नमः। ॐ कालाय नमः। ॐ लोकदात्रे नमः। ॐ गुणाकराय नमः। ॐ सिंहशार्दूलरूपाय नमः। ॐ आर्धचर्माम्बरावृताय नमः। ॐ कालयोगिने नमः। ॐ महानादाय नमः। ॐ सर्वकामाय नमः। ॐ चतुष्पदाय नमः। ॐ निशाचराय नमः। ॐ प्रेतचारिणे नमः। ॐ भूतचारिणे नमः। ॐ महेश्वराय नमः। ॐ बहुभूताय नमः। ॐ बहुधराय नमः। ॐ स्वर्बाणवे नमः। ॐ अमिताय नमः। ॐ गतये नमः। ॐ नृत्यप्रियाय नमः। ॐ नित्यनर्ताय नमः। ॐ नर्तकाय नमः। ॐ सर्वलालसाय नमः। ॐ घोराय नमः। ॐ महातपसे नमः। ॐ पाशाय नमः। ॐ नित्याय नमः। ॐ गिरिरुहाय नमः। ॐ नभसे नमः। ॐ सहस्रहस्ताय नमः। ॐ विजयाय नमः। ॐ व्यवसायाय नमः। ॐ अतीन्द्रियाय नमः। ॐ अदर्शनाय नमः। ॐ दर्शनात्मने नमः। ॐ यज्ञज्ञे नमः। ॐ कामनाशकाय नमः। ॐ दक्षयागापहारिणे नमः। ॐ सुसहाय नमः। ॐ मध्यमाय नमः। ॐ तेजोपहारिणे नमः। ॐ बलग्ने नमः। ॐ मुदिताय नमः। ॐ अर्थाय नमः। ॐ अजिताय नमः। ॐ अबराय नमः। ॐ गम्भीरघोषाय नमः। ॐ गम्भीराय नमः। ॐ गम्भीरबलभागनाय नमः। ॐ न्यग्रोधरूपाय नमः। न्यग्रोधाय नमः। ॐ वृक्षकर्णस्थितये नमः। ॐ विभाय नमः। ॐ सुतीक्ष्णदशनाय नमः। ॐ महाकायाय नमः। ॐ महाननाय नमः। ॐ विश्वक्षेणाय नमः। ॐ हरये नमः ॐ यज्ञाय नमः ॐ संयुगापीडभागनाय नमः ॐ तीक्ष्णदापाय नमः ॐ हर्यस्वाय नमः ॐ सहायाय नमः ॐ कर्मकालविदे नमः ॐ विष्णुप्रसादिताय नमः ॐ यज्ञाय नमः ॐ समुद्राय नमः ॐ बडबामुखाय नमः ॐ उतासनसहाय नमः ॐ प्रशान्तात्मने नमः ॐ उतासनाय नमः ॐ उग्रतेजसे नमः ॐ महातेजसे नमः ॐ जन्याय नमः ॐ विजयकालविदे नमः ॐ ज्योतिषामयनाय नमः ॐ सिद्धये नमः ॐ सर्वविग्रहाय नमः ॐ सिकिने नमः ॐ मुण्डिने नमः ॐ जटिने नमः ॐ ज्वालिने नमः ॐ मूर्तिजाय नमः ॐ मूर्धकाय नमः ॐ बलिने नमः ॐ वैनविने नमः ॐ पनविने नमः ॐ तालिने नमः ॐ कलिने नमः ॐ कालघटङ्कटाय नमः ॐ नक्षत्रविग्रहमतये नमः ॐ गुणबुद्धये नमः ॐ लयाय नमः ॐ अगमाय नमः ॐ प्रजापतये नमः ॐ विश्वबाहवे नमः ॐ विभागाय नमः ॐ सर्वगाय नमः ॐ अमुकाय नमः ॐ विमोचनाय नमः ॐ सुसरणाय नमः ॐ हिरण्यकवचोद्भवाय नमः ॐ मेद्रजाय नमः ॐ बलचारिणे नमः ॐ महीचारिणे नमः ॐ श्रुताय नमः ॐ सर्वतूर्यविनोदिने नमः ॐ सर्वतोद्यपरिग्रहाय नमः ॐ व्यालरूपाय नमः ॐ गुहावासिने नमः ॐ गुहाय नमः ॐ मालिने नमः ॐ तरङ्गविदे नमः ॐ त्रिदशाय नमः ॐ त्रिकालदृशे नमः ॐ कर्म सर्वबन्धविमोचनाय नमः ॐ असुरेन्द्राणां बन्धनाय नमः ॐ युधिशत्रुविनाशनाय नमः ॐ साङ्ख्यप्रसादाय नमः ॐ दुर्वाससे नमः ॐ सर्वसाधुनिषेविताय नमः ॐ प्रस्कन्दनाय नमः ॐ विभागज्ञाय नमः ॐ अतुल्याय नमः ॐ यज्ञभागविदे नमः ॐ सर्वभासाय नमः ॐ सर्वचारिणे नमः ॐ दुर्वासाय नमः ॐ वासपाय नमः ॐ अमराय नमः ॐ हेमाय नमः ॐ हेमकराय नमः ॐ निष्कर्माय नमः ॐ सर्वधारिणे नमः ॐ धरोत्तमाय नमः ॐ लोहिताक्षाय नमः ॐ महाक्षाय नमः ॐ विजयाक्षाय नमः ॐ विशारदाय नमः ॐ सङ्ग्रहाय नमः ॐ निग्रहाय नमः ॐ कर्त्रे नमः ॐ सर्पचीरनिवासनाय नमः ॐ मुख्याय नमः ॐ अमुख्याय नमः ॐ देहाय नमः ॐ काहलये नमः ॐ सर्वकामदाय नमः ॐ सर्वकालप्रसादाय नमः ॐ सुबलाय नमः ॐ बलरूपधृते नमः ॐ सर्वकामवराय नमः ॐ सर्वदाय नमः ॐ सर्वतोमुखाय नमः ॐ आकाशनिर्विरूपाय नमः ॐ निपातिने नमः ॐ अवसाय नमः ॐ गगाय नमः ॐ रौद्ररूपाय नमः ॐ हंसवे नमः ॐ आदित्याय नमः ॐ बहुरश्मये नमः ॐ सुवर्चसिने नमः ॐ अशुभेगाय नमः ॐ महावेगाय नमः ॐ मनोवेगाय नमः ॐ निशाचराय नमः ॐ सर्वभाषिणे नमः ॐ श्रियाभाषिणे नमः ॐ उपदेशकराय नमः ॐ अकराय नमः ॐ मुनये नमः ॐ आत्मनिरालोकाय नमः ॐ संभग्नाय नमः ॐ सहस्रदाय नमः ॐ पक्षिणे नमः ॐ पक्षरूपाय नमः ॐ अतिदीप्ताय नमः ॐ विशाम्पतये नमः ॐ उन्मादाय नमः ॐ मदनाय नमः ॐ कामाय नमः ॐ अश्वत्थाय नमः ॐ अर्थकराय नमः ॐ यशसे नमः ॐ वामदेवाय नमः ॐ वामाय नमः ॐ प्राचे नमः ॐ दक्षिणाय नमः ॐ वामनाय नमः ॐ सिद्धयोगिने नमः ॐ महर्षये नमः ॐ सिद्धार्थाय नमः ॐ सिद्धसाधकाय नमः ॐ भिक्षवे नमः ॐ भिक्षुरूपाय नमः ॐ विपनाय नमः ॐ मृतवे नमः ॐ अव्ययाय नमः ॐ महासेनाय नमः ॐ विशाखाय नमः ॐ षष्टिभागाय नमः ॐ गवाम्पतये नमः ॐ वज्रहस्ताय नमः ॐ विष्कम्भिने नमः ॐ चमूस्तम्भनाय नमः ॐ वृत्तावृत्तकराय नमः ॐ तालाय नमः ॐ मदवे नमः ॐ मधुकलोचनाय नमः ॐ वाचस्पत्याय नमः ॐ वाचसनाय नमः ॐ नित्यमाश्रितपूजिताय नमः ॐ ब्रह्मचारिणे नमः ॐ लोकचारिणे नमः ॐ सर्वचारिणे नमः ॐ विचारविदे नमः ॐ ईशानाय नमः ॐ ईश्वराय नमः ॐ कालाय नमः ॐ निशाचारिणे नमः ॐ पिनाकभृते नमः ॐ निमितस्थाय नमः ॐ निमिताय नमः ॐ नन्दये नमः ॐ नन्दिकराय नमः ॐ हरये नमः ॐ नन्दीश्वराय नमः ॐ नन्दिने नमः ॐ नन्दनाय नमः ॐ नन्दिवर्धनाय नमः ॐ बकहारिणे नमः ॐ निहन्त्रे नमः ॐ कालाय नमः ॐ ब्रह्मणे नमः ॐ पितामहाय नमः ॐ चतुर्मुखाय नमः ॐ महालिङ्गाय नमः ॐ चारुलिङ्गाय नमः ॐ लिङ्गाध्यक्षाय नमः ॐ सुराध्यक्षाय नमः ॐ योगाध्यक्षाय नमः ॐ युगावहाय नमः ॐ बीजाध्यक्षाय नमः ॐ बीजकर्त्रे नमः ॐ अध्यात्मानुगताय नमः ॐ बलाय नमः ॐ इतिहासाय नमः ॐ सङ्कल्पाय नमः ॐ गौतमाय नमः। ओम निशाकराय नमः ॐ दम्भाय नमः ॐ मदम्बाय नमः ॐ वैदम्बाय नमः ॐ वश्याय नमः ॐ वसकराय नमः ॐ गवये नमः ॐ लोककर्त्रे नमः ॐ पशुपतये नमः ॐ महाकर्त्रे नमः ॐ अनौषधाय नमः ॐ अक्षराय नमः ॐ परमाय ब्रह्मणे नमः ॐ बलवते नमः ॐ चक्राय नमः ॐ नीतये नमः ॐ अनीतये नमः ॐ शुद्धात्मने नमः ॐ शुद्धाय नमः ॐ मान्याय नमः ॐ गतागताय नमः ॐ बहुप्रसादाय नमः ॐ सुस्वप्नाय नमः ॐ दर्पणाय नमः ॐ अमित्रजिते नमः ॐ वेदकाराय नमः ॐ मन्त्रकाराय नमः ॐ विदुषे नमः ॐ समरमर्दनाय नमः ॐ महामेघनिवासिने नमः ॐ महाघोराय नमः ॐ वशिने नमः ॐ कराय नमः ॐ अग्निज्वालाय नमः ॐ महाज्वालाय नमः ॐ अतिधूम्राय नमः ॐ उताय नमः ॐ अभिषे नमः ॐ वृषणाय नमः ॐ शङ्कराय नमः ॐ नित्यं वच्चस्विने नमः ॐ धूमकेतनाय नमः ॐ नीलाय नमः ॐ अङ्गलुब्धाय नमः ॐ शोभनाय नमः ॐ निरभग्राय नमः ॐ स्वस्तिदाय नमः ॐ स्वस्ति बाबाय नमः ॐ भागिने नमः ॐ भागकराय नमः ॐ लघवे नमः ॐ उत्सङ्गाय नमः ॐ महाङ्गाय नमः ॐ महागर्भपरायणाय नमः ॐ कृष्णवर्णाय नमः ॐ सुवर्णाय नमः ॐ सर्वदेवी नामविन्द्रियाय नमः ॐ महापादाय नमः ॐ महाहस्ताय नमः ॐ महाकायाय नमः ॐ महायशसे नमः ॐ महामूर्त्ने नमः ॐ महामात्राय नमः ॐ महानेत्राय नमः ॐ निशाल्याय नमः ॐ महान्तकाय नमः ॐ महाकर्णाय नमः ॐ महोष्टाय नमः ॐ महाहनवे नमः ॐ महानासाय नमः ॐ महाकम्बवे नमः ॐ महाग्रीवाय नमः ॐ श्मशानभाजे नमः ॐ महाभक्षसे नमः ॐ महोरस्काय नमः ॐ अंतरात्मने नमः ॐ मृगालयाय नमः ॐ लम्बनाय नमः ॐ लम्बितोष्टाय नमः ॐ महामायाय नमः ॐ पयोनिधये नमः ॐ महादन्ताय नमः ॐ महादंष्ट्राय नमः ॐ महाजिह्वाय नमः ॐ महामुखाय नमः ॐ महानकाय नमः ॐ महारोम्णे नमः ॐ महाकोशाय नमः ॐ महाजटाय नमः ॐ प्रसन्नाय नमः ॐ प्रसादाय नमः ॐ प्रत्ययाय नमः ॐ गिरिसाधनाय नमः ॐ स्नेहनाय नमः ॐ अस्नेहनाय नमः ॐ अजिताय नमः ॐ महामुनये नमः ॐ वृक्षाकराय नमः ॐ वृक्षकेतवे नमः ॐ अनलाय नमः ॐ वायुभागनाय नमः ॐ गण्डलिने नमः ॐ मेरुधाम्ने नमः ॐ देवाधिपतये नमः ॐ अथर्वशीर्षाय नमः ॐ सामास्याय नमः ॐ वृक्षसहस्रामितेक्षणाय नमः ॐ यजुपादभुजाय नमः ॐ गुह्याय नमः ॐ प्रकाशाय नमः ॐ जङ्गमाय नमः ॐ अमोघार्ताय नमः ॐ प्रसादाय नमः ॐ अभिगम्याय नमः ॐ सुदर्शनाय नमः ॐ उपकाराय नमः ॐ प्रियाय नमः ॐ सर्वस्मै नमः ॐ कनकाय नमः ॐ काञ्चनच्छवये नमः ॐ नाभये नमः ॐ नन्दिकराय नमः ॐ बाबाय नमः ॐ पुष्करस्तपतये नमः ॐ स्थिराय नमः ॐ द्वादशाय नमः ॐ त्रासनाय नमः ॐ आद्याय नमः ॐ यज्ञाय नमः ॐ यज्ञसमाहिताय नमः ॐ नक्ताय नमः ॐ कलये नमः ॐ कालाय नमः ॐ मकराय नमः ॐ कालपूजिताय नमः ॐ सगनाय नमः ॐ गणकाराय नमः ॐ भूतभागणसारथे नमः ॐ भस्मास्याय नमः ॐ भस्मगोप्त्रे नमः ॐ भस्मभूताय नमः ॐ तरवे नमः ॐ गणाय नमः ॐ लोकपालाय नमः ॐ अलोकाय नमः ॐ महात्मने नमः ॐ सर्वपूजिताय नमः ॐ शुक्लाय नमः ॐ त्रिशुक्लाय नमः ॐ सम्पन्नाय नमः ॐ सुसभे नमः ॐ भूतनिसेविताय नमः ॐ आश्रमस्थाय नमः ॐ क्रियावस्थाय नमः ॐ विश्वकर्मपतये नमः ॐ वराय नमः ॐ विशालशाखाय नमः ॐ ताम्रोष्टाय नमः ॐ अम्बुजालाय नमः ॐ सुनिज्जलाय नमः ॐ कपिलाय नमः ॐ कपिसाय नमः ॐ शुक्लाय नमः ॐ आयुषे नमः ॐ पराय नमः ॐ अपराय नमः ॐ गन्धर्वाय नमः ॐ आदितये नमः ॐ तार्क्ष्याय नमः ॐ सुविज्ञेयाय नमः ॐ सुधारदाय नमः ॐ परस्पदाय नमः ॐ देवाय नमः ॐ अनुकारिणे नमः ॐ सुबान्धवाय नमः ॐ तुम्बवीनाय नमः ॐ महाक्रोधाय नमः ॐ ऊर्ध्वरेतसे नमः ॐ जलेश्याय नमः ॐ उग्राय नमः ॐ वंसकाय नमः ॐ वंसाय नमः ॐ वंसनाथाय नमः ॐ अनिन्दिताय नमः ॐ सर्वाङ्गरूपाय नमः ॐ मायाविने नमः ॐ सुहृदे नमः ॐ अनिलाय नमः ॐ अनलाय नमः ॐ बन्धनाय नमः ॐ बन्धकर्त्रे नमः ॐ सुबन्धनविमोचनाय नमः ॐ सयज्ञार्ये नमः ॐ सकामार्ये नमः ॐ महादंष्ट्राय नमः ॐ महायुधाय नमः ॐ बहुधानिन्दिताय नमः ॐ सर्वाय नमः ॐ शङ्कराय नमः ॐ शङ्कराय नमः ॐ मदनाय नमः ॐ अमरेशाय नमः ॐ महादेवाय नमः ॐ विश्वदेवाय नमः ॐ सुरारिघ्ने नमः ॐ ऐर्बुध्न्याय नमः ॐ अनिलापाय नमः ॐ चेकितानाय नमः ॐ हविषे नमः ॐ अजैकपते नमः ॐ कापालिने नमः ॐ त्रिसङ्गवे नमः ॐ अजिताय नमः ॐ शिवाय नमः ॐ धन्वन्तरये नमः ॐ धूमकेतवे नमः ॐ स्कन्दाय नमः ॐ वैश्रवणाय नमः ॐ धात्रे नमः ॐ शक्राय नमः ॐ विष्णवे नमः ॐ मित्राय नमः ॐ त्वष्ट्रे नमः ॐ ध्रुवाय नमः ॐ धराय नमः ॐ प्रभावाय नमः ॐ सर्वगाय वायवे नमः ॐ अयर्यम्ने नमः ॐ सवित्रे नमः ॐ रवये नमः ॐ उषङ्गवे नमः ॐ विधात्रे नमः ॐ मान्धात्रे नमः ॐ भूतभावनाय नमः ॐ विभवे नमः ॐ वर्णविभाविने नमः ॐ सर्वकामगुणाभहाय नमः ॐ पद्मनाभाय नमः ॐ महागर्भाय नमः ॐ चन्द्रवक्त्राय नमः ॐ अनिलाय नमः ॐ अनलाय नमः ॐ बलवते नमः ॐ उपशान्ताय नमः ॐ पुराणाय नमः ॐ पुण्यचञ्चुरिणे नमः ॐ जयाय नमः ॐ कुरुकर्त्रे नमः ॐ गुरुवासिने नमः ॐ कुरुभूताय नमः ॐ गुणौषधाय नमः ॐ सर्वास्याय नमः ॐ दर्पचारिणे नमः ॐ सर्वेषां प्राणिनां पतये नमः ॐ देवदेवाय नमः ॐ सुखासक्ताय नमः ॐ सते नमः ॐ असते नमः ॐ सर्वरत्नविदे नमः ॐ कैलासगिरिवासिने नमः ॐ हिमवद्गिरिसंश्रयाय नमः ॐ। कूलहारिणे नमः ॐ कूलकर्त्रे नमः ॐ बहुविद्याय नमः ॐ बहुप्रदाय नमः ॐ वणिजाय नमः ॐ वर्धकिने नमः ॐ वृक्षाय नमः ॐ बकुलाय नमः ॐ चन्दनाय नमः ॐ सताय नमः ॐ सारग्रीवाय नमः ॐ महाजत्रवे नमः ॐ अलोलाय नमः ॐ महोषधाय नमः ॐ सिद्धार्थकारिणे नमः ॐ सिद्धार्थचन्दो व्याकरणो रुद्धाय नमः ॐ सिंहनादाय नमः ॐ सिंहदंष्टाय नमः ॐ सिंहकाय नमः ॐ सिंहभागनाय नमः ॐ प्रभावात्मने नमः ॐ जगत्कालस्थानाय नमः ॐ लोकहिताय नमः ॐ तरवे नमः ॐ सारङ्गाय नमः ॐ नवचक्राङ्गाय नमः ॐ केतुमालिने नमः ॐ स्वभावनाय नमः ॐ भूतालयाय नमः ॐ भूतपतये नमः ॐ अहोरात्राय नमः ॐ अनिन्दिताय नमः ॐ सर्वभूतानां बाहित्रे नमः ॐ निलयाय नमः ॐ विभवे नमः ॐ भवाय नमः ॐ अमोघाय नमः ॐ संयताय नमः ॐ अश्वाय नमः ॐ भोजनाय नमः ॐ प्राणधारणाय नमः ॐ धृतिमते नमः ॐ मतिमते नमः ॐ दक्षाय नमः ॐ सत्कृताय नमः ॐ युगाधिपाय नमः ॐ गोपालये नमः ॐ गोपतये नमः ॐ ग्रामाय नमः ॐ गोचर्मवसनाय नमः ॐ हरये नमः ॐ हिरण्यबाहवे नमः ॐ प्रवेशिनां गुहापालाय नमः ॐ प्रकृष्टार्ये नमः ॐ महाहर्षाय नमः ॐ जितकामाय नमः ॐ जितेन्द्रियाय नमः ॐ कान्ताराय नमः ॐ सुवासाय नमः ॐ तपःसक्ताय नमः ॐ रतये नमः ॐ नराय नमः ॐ महागीताय नमः ॐ महानृत्याय नमः ॐ अप्सरोगणसेविताय नमः ॐ महाकेतवे नमः ॐ महाधातवे नमः ॐ नैकसानुचराय नमः ॐ छलाय नमः ॐ आवेदनीयाय नमः ॐ आदेशाय नमः ॐ सर्वगन्धसुखावहाय नमः ॐ तोरणाय नमः ॐ तारणाय नमः ॐ वाताय नमः ॐ वर्धिने नमः ॐ पतिकेचराय नमः ॐ संयोगाय वर्धनाय नमः ॐ वृद्धाय नमः ॐ अतिवृद्धाय नमः ॐ गुणाधिकाय नमः ॐ नित्यात्मसहाय नमः ॐ देवासुरपतये नमः ॐ पतये नमः ॐ युक्ताय नमः ॐ युक्तभागवे नमः ॐ दिवि सुपर्मणो देवाय नमः ॐ आषाढाय नमः ॐ सुषाढाय नमः ॐ ध्रुवाय नमः ॐ हरिणाय नमः ॐ हराय नमः ॐ आवर्तमानेभ्यो वपुषे नमः ॐ वसुश्रेष्ठाय नमः ॐ महापताय नमः ॐ शिरोहारिणे नमः ॐ विमर्शनाय नमः ॐ सर्वलक्षणरक्षिताय नमः ॐ अक्षरतयोगिने नमः ॐ सर्वयोगिने नमः ॐ महाबलाय नमः ॐ समाम्नायाय नमः ॐ असमाम्नायाय नमः ॐ तीर्थदेवाय नमः ॐ महारथाय नमः ॐ निर्जीवाय नमः ॐ जीवनाय नमः ॐ मन्त्राय नमः ॐ शुभाक्षाय नमः ॐ बहुकर्कसाय नमः ॐ रत्नप्रभूताय नमः ॐ रक्ताङ्गाय नमः ॐ महार्णवनिपानविदे नमः ॐ मूलाय नमः ॐ विशालाय नमः ॐ अमृताय नमः ॐ व्यक्ताव्यक्ताय नमः ॐ तपोनिधे नमः ॐ आरोगणाय नमः ॐ अतिरोहाय नमः ॐ शीलधारिणे नमः ॐ महायशसे नमः ॐ सेनाकल्पाय नमः ॐ महाकल्पाय नमः ॐ योगाय नमः ॐ युगकराय नमः ॐ हरये नमः ॐ युगरूपाय नमः ॐ महारूपाय नमः ॐ महानागहनाय नमः ॐ वदनाय नमः नमः ॐ न्यायनिर्वपणाय नमः ॐ पादाय नमः ॐ पण्डिताय नमः ॐ अचलोपमाय नमः ॐ बहुमालाय नमः ॐ महामालाय नमः ॐ शशिनेहर शशिहर सुलोचनाय नमः ॐ विस्तारलवणकूपाय नमः ॐ त्रियुगाय नमः ॐ सफलोदयाय नमः ॐ त्रिलोचनाय नमः ॐ विषन्नाङ्गाय नमः ॐ मणिविद्याय नमः ॐ जटाद्राय नमः ॐ बिन्दवे नमः ॐ विसर्गाय नमः ॐ सुमुखाय नमः ॐ सदाय नमः ॐ सर्वायुधाय नमः ॐ सहाय नमः ॐ निवेदनाय नमः ॐ सुखाजाताय नमः ॐ सुगन्धाराय नमः ॐ महाधनुषे नमः ॐ गन्धपालि भगवते नमः ॐ सर्वकर्माणामुत्थानाय नमः ॐ मन्तान बहुलभावे नमः ॐ सकलाय नमः ॐ सर्वलोचनाय नमः ॐ तलस्थालाय नमः ॐ करस्थालिने नमः ॐ ऊर्ध्वसंहननाय नमः ॐ महते नमः ॐ छत्राय नमः ॐ सुच्छत्राय नमः ॐ विख्यातलोकाय नमः ॐ सर्वाश्रयक्रमाय नमः ॐ मुण्डाय नमः ॐ विरूपाय नमः ॐ विकृताय नमः ॐ दण्डिने नमः ॐ कुण्डिने नमः ॐ विकुर्बाणाय नमः ॐ हर्यक्षाय नमः ॐ ककुभाय नमः ॐ वज्रिणे नमः ॐ शतजिह्वाय नमः ॐ सहस्रपादे नमः ॐ सहस्रमूर्ते नमः ॐ देवेन्द्राय नमः ॐ सर्वदेवमयाय नमः ॐ गुरवे नमः ॐ सहस्रभाग्मे नमः ॐ सर्वाङ्गाय नमः ॐ शरण्याय नमः ॐ सर्वलोककृते नमः ॐ पवित्राय नमः ॐ त्रिककुन्मन्त्राय नमः ॐ कनिष्ठाय नमः ॐ कृष्णपिङ्गलाय नमः ॐ ब्रह्मदण्डविनिर्मात्रे नमः ॐ शतग्निवासशक्तिमते नमः ॐ पद्मगर्भाय नमः ॐ महागर्भाय नमः ॐ ब्रह्मगर्भाय नमः ॐ जलजोद्भवाय नमः ॐ कपस्तये नमः ॐ ब्रह्मकृते नमः ॐ ब्रह्मिणे नमः ॐ ब्रह्मविदे नमः ॐ ब्राह्मणाय नमः ॐ गतये नमः ॐ अनन्तरूपाय नमः ॐ नैकात्मने नमः ॐ स्वयंभुवदिग्मतेजसे नमः ॐ उर्ध्वगात्मने नमः ॐ पशुपतये नमः ॐ भातरम्माय नमः ॐ मनोजवाय नमः ॐ चन्दनिने नमः ॐ पद्मनालाग्राय नमः ॐ सुरभ्युतारणाय नमः ॐ नराय नमः ॐ कर्णिकारमहास्रग्मिणे नमः ॐ नीलमौलये नमः ॐ पिनाकधृते नमः ॐ उमापतये नमः ॐ उमाकान्ताय नमः ॐ जाह्नवीधृते नमः ॐ उमातभाय नमः ॐ बराबराहाय नमः ॐ वरदाय नमः ॐ वरेण्याय नमः ॐ सुमहात्मनाय नमः ॐ महाप्रसादाय नमः ॐ दमनाय नमः ॐ शत्रुघ्ने नमः ॐ श्वेतपिङ्गलाय नमः ॐ प्रीतात्मने नमः ॐ परमात्मने नमः ॐ प्रयतात्मने नमः ॐ प्रतानधृते नमः ॐ सर्वपार्श्वमुखाय नमः ॐ त्रयक्षाय नमः ॐ धर्मसाधारणोपराय नमः ॐ चराचरात्मने नमः ॐ सूक्ष्मात्मने नमः ॐ मृताय नमः ॐ गोरुषेश्वराय नमः ॐ साध्यर्षे नमः ॐ वसुरादित्याय नमः ॐ विवस्वते नमः ॐ सवितामृताय नमः ॐ व्यासाय नमः ॐ सर्गाय नमः ॐ सुसंक्षेपाय नमः ॐ विस्तराय नमः ॐ पर्याय नराय नमः ॐ ऋतवे नमः ॐ संवत्सराय नमः ॐ मासाय नमः ॐ पक्षाय नमः ॐ संख्या समाप्नाय नमः ॐ कलाभ्यो नमः ॐ काष्ठाभ्यो नमः ॐ लवेभ्यो नमः ॐ मात्राभ्यो नमः ॐ मुहूर्ताक्षपाभ्यो नमः ॐ क्षणेभ्यो नमः ॐ विश्वक्षेत्राय नमः ॐ प्रजाबीजाय नमः ॐ लिंगाय नमः ॐ आद्यनिर्गमाय नमः ॐ सते नमः ॐ असते नमः ॐ व्यक्ताय नमः ॐ अव्यक्ताय नमः ॐ पित्रे नमः ॐ मात्रे नमः ॐ पितामहाय नमः ॐ स्वर्गद्वाराय नमः ॐ प्रजाद्वाराय नमः ॐ मोक्षद्वाराय नमः ॐ त्रिविष्टुपाय नमः ॐ निर्वाणाय नमः ॐ लादनाय नमः ॐ ब्रह्मलोकाय नमः ॐ परायगतये नमः ॐ देवासुरविनिर्मात्रे नमः ॐ देवासुरपरायणाय नमः ॐ देवासुरगुरवे नमः ॐ देवाय देवासुर नमः ॐ देवासुर नमस्कृताय नमः ॐ देवासुर महामात्राय नमः ॐ देवासुरगणाश्रयाय नमः ॐ देवासुरगणाध्यक्षाय नमः ॐ देवासुरगणाग्रण्ये नमः ॐ देवादिदेवाय नमः ॐ देवर्षे नमः ॐ देवासुरवरप्रदाय नमः ॐ देवासुरेश्वराय नमः ॐ विश्वाय नमः ॐ देवासुरमहेश्वराय नमः ॐ सर्वदेवमयाय नमः ॐ अचिन्त्याय नमः ॐ देवतात्मने नमः ॐ आत्मसंभवाय नमः ॐ उद्भिदे नमः ॐ त्रिविक्रमाय नमः ॐ वैद्याय नमः ॐ विरजाय नमः ॐ नीरजाय नमः ॐ अमराय नमः ॐ ईड्याय नमः ॐ हस्तीश्वराय नमः ॐ व्याघ्राय नमः ॐ देवसिंहाय नमः ॐ नरर्षभाय नमः ॐ विबुधाय नमः ॐ अग्रवराय नमः ॐ सूक्ष्माय नमः ॐ सर्वदेवाय नमः ॐ तपोमयाय नमः ॐ सुयुक्ताय नमः ॐ शोभनाय नमः ॐ वज्रिणे नमः ॐ प्रसानां प्रभवाय नमः ॐ अव्ययाय नमः ॐ गुहाय नमः ॐ कान्ताय नमः ॐ निजाय सर्गाय नमः ॐ पवित्राय नमः ॐ सर्वभावनाय नमः ॐ शृङ्गिने नमः ॐ शृङ्गप्रियाय नमः ॐ बभ्रुवे नमः ॐ राजराजाय नमः ॐ निरामयाय नमः ॐ अभिरामाय नमः ॐ सुरगणाय नमः ॐ विरामाय नमः ॐ सर्वसाधनाय नमः ॐ ललाटक्षाय नमः ॐ विश्वदेवाय नमः ॐ हरिणाय नमः ॐ ब्रह्मवर्चसाय नमः ॐ स्थावराणां पतये नमः ॐ नियमेन्द्रियवर्धनाय नमः ॐ सिद्धार्थाय नमः ॐ सिद्धभूतार्थाय नमः ॐ अचिन्त्याय नमः ॐ सत्यव्रताय नमः ॐ सुतये नमः ॐ व्रताधिपाय नमः ॐ परस्मै नमः ॐ ब्रह्मणे नमः ॐ भक्तानां परमागते नमः ॐ विमुक्ताय नमः ॐ मुक्ततेजसे नमः ॐ श्रीमते नमः ॐ श्रीवर्धनाय नमः ॐ जगते नमः ॐ श्री सांब सदाशिवाय नमः। ॐ नमः शिवाय। ॐ नमः शिवाय। ॐ नमः शिवाय। अपना हाथ आगे करिए सब। आंख।